मंगलम मंगलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः तत्कृतायास्तु मंगलम्। ओम तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवेव चक्षुराददं तद्विप्रासो विपण्यवो जागृवां सस्समिन्धते विष्णोर्यत्परमं पदं पर्याप्यानन्दराजाय सर्वस्तोमोदिरात्र उत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं चेत् ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम वज्रणखाय विद्महे तीक्ष्णगोष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। देवदेवस्य अनन्तभोगोऽस्तु देव्योः अनन्तानन्दभोगो अस्तु।